कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते षष्ठस्कन्धे अथ चतुर्दशोऽध्यायः। परीक्षित उवाच रजस्तमस्वभावस्य ब्रह्मन्वृत्तस्य पाप्मनः नारायणे भगवति कथमासीदृढामतिः। देवानां शुद्धसत्त्वानां ऋषीणां चामलात्मनां भक्तिर्मुकुन्दचरणे न प्रायेणोपजायते। रजोभिः समसङ्ख्याता पार्थिवैरिह जन्तवः तेषां ये केचनेहन्ते श्रेयो वै मनुजादयः। प्रायो मुमुक्षवस्तेषां केचनैवै द्विजोत्तम मुमुक्षाणां सहस्रेषु कश्चिन्मुच्येत सिद्ध्यति। मुक्तानामपि सिद्धानां नारायणपरायणः सुदुर्लभः प्रशान्तात्मा कोटिष्वपि महामुनि। वृत्तस्तु स कथं पापः सर्वलोकोपतापनः इत्थं दृढमतिः कृष्ण आसीत् संग्राम उल्वणे। अत्र न संशयो भूयात् श्रोतुं कौतूहलं प्रभो यः पौरुषेण समरे सहस्राक्षमतोषयत्। सूत उवाच परीक्षितोऽथ सम्प्रश्नं भगवान् वादरायणिः निशम्य श्रद्धानस्य प्रतिनन्द्य वचो ब्रवीत्। श्रीशुक उवाच शृणुष्वावहितो राजन् इतिहासमिमं यथा श्रुतं द्वैपायनमुखान् नारदादेवलादपि। आशीर्राजा सार्वभौमः शूरसेनेषु वै नृप चित्रकेतुरिति ख्यातो यस्यासीत् कामधुग्महि। तस्य भार्या सहस्राणि दशाभवन् शान्तानि कश्चापि नृपो न लेभे तासु सन्ततिं। रूपौदार्यवयो जन्म विद्यैश्वर्यश्रियादिभिः सम्पन्नस्य गुणैः सर्वैः चिन्तावन्ध्यापतेरभूत्। न तस्य सम्पदः सर्वा महिष्यो वामलोचनाः सार्वभौमस्य भूश्चेयम् अभवन् प्रीतिहेतवः। तस्यैकदा तु भवनम् अङ्गिरां भगवान् ऋषिः लोकानुचरेन्नेतान् उपागच्छद्यदच्छया। तं पूजयित्वा विधिवत् प्रत्युत्थानार्हणादिभिः कृतातिथ्यमुपासीदत् सुखासीनं समाहितः। महर्षि तमुपासीनं प्रशयावनतं खितौ प्रतिपूज्य महाराज समाभाष्येदमब्रवीत्। अङ्गिरा उवाच अपि तेनामयं स्वस्ति प्रकृतीनां तथात्मनः यथा प्रकृतिभिर्गुप्तः पुमान् राजापि सप्तभिः। आत्मानं प्रकृतिश्वद्धा निधाय श्रेय आप्नुयात् राज्ञा तथा प्रकृतयो नरदेवाहिताधयः। अपि दारा प्रजामात्या भृत्या शृण्वोऽथ मन्त्रिणः पौरा जानपदा भूपा आत्मजा वशवर्तिनः। यस्यात्मानुवशश्चेतत् स्यात् सर्वे तद्वशगा इमे लोकाशपाला यच्छन्ति सर्वे बलिमतन्द्रिताः। आत्मनः प्रीयते नात्मा परतः स्वत एव वा लक्ष्ये लब्धकामं त्वां चिन्तया शवलं मुखम्। एवं विकल्पितो राजन् विदुषा मुनिनापि सः प्रशयावनतोऽव्याह प्रजाकामस्ततो मुनिम्। चित्रकेतुरुवाच भगवन् किं न विदितं तपोज्ञानसमाधिभिः योगिनां ध्वस्तपापानां बहिरन्तशरीरिषु। तथापि पृच्छतो ब्रूयां ब्रह्मन्नात्मनि चिन्ततं भवतो विदुषश्चापि नोदितस्त्वदनुज्ञया। लोकपालैरपि प्रार्थ्या साम्राज्यैश्वर्यसम्पदः न नन्दयन्त्यप्रजमां क्षुत्रिट्काममिवापरे।
ततः पाहि महाभाग पूर्वैषः गतं तमः यथा तरे मदुस्तारं प्रजया तद्विदेहिनः। श्रीशुक उवाच इत्यर्थितः स भगवान् कृपालुर्ब्रह्मणः शपयित्वा चरुं त्वाश्रं त्वष्टारमजयद्विभुः। ज्येष्ठा श्रेष्ठा च या राज्ञो महिषीणां च भारत नाम्नां कृतद्युतिस्तस्यै यज्ञोच्छिष्टमदाद्विजः। अथाहन प्रतिं राजन् भवितैकस्तवात्मजः हर्षशोकप्रदस्तुभ्यम् इति ब्रह्मश्रुतो ययौ। सापि तत्प्राशनादेव चित्रकेतोरधारयत् गर्वं कृतद्युतिर्देवी कृतकाग्नेरिवात्मजम्। तस्या अनुदिनं गर्वः शुक्लपक्ष इवोडुपः विवदे सूरसेनेश तेजसा शनकैर्नृप। अथ काल उपावृत्ते कुमारसमजायत जनयन् शूरसेनानां शृण्वतां परमां मुदम्। हृष्टो राजा कुमारस्य स्नातशुचिरलङ्कृतः द्वाचयित्वा शिशो विप्रे कारयामास जातकम्। तेभ्यो हिरण्यं रजतं वाशांस्याभरणानि च ग्रामान् हयान् गजान् प्रादात् धेनुर्नामबुधानिषत्। ववर्ष काममन्येषां पर्जन्य इव देहिनां धन्यं यशस्यम् आयुष्यं कुमारस्य महामनाः। कृच्छलब्धेथ राजर्षिर्तनयेनूदिनं पितुः यथा निःस्वस्य कृच्छाप्ते धने स्नेहोन्वर्धत। मातुस्पतितरां पुत्रे स्नेहो मोहसमुद्भव कृतद्युतेशपत्नीनां प्रजाकामज्वरोऽभवत्। चित्रकेतोरतिर्प्रीतिर्यथादारे प्रजावती न तथान्येषु संयज्ञे बालं लालयतोन्वहम्। तापर्यतप्यनात्मानं गर्हयन्तोऽभ्यसूयया आनपत्येन दुःखेन राज्ञो नादरणेन च। धिक्प्रजां स्त्रियं पापां प्रत्युश्चाग्रहसम्मतां सुप्रजाभिः सपत्नीभिर्दासीमिव तिरस्कृताम्। दासीनां कोऽनुसन्तापः स्वामिनः परिचर्यया अभीक्ष्णं लब्धमानानां दास्यादासीव दुर्भगा। एवं सन्धीयमानानां सौपत्न्या पुत्रसम्पदा राज्ञो संवृतवृत्तीनां विद्वेषो बलवानभूत्। विद्वेषनष्टमतयः स्त्रियो दारुणचेतसः गरं ददुः कुमाराय दुर्मर्षां नृपतिं प्रति। कृतद्युतिरजानन्ति सौपत्नीनाम् अघं महत् सुप्त एवेति संचिन्त्य निरीक्ष्य व्यचरद्गृहे। शयानं सुचिरं बालम् उपधार्य मनीषिणी पुत्रमानय मे भद्रे इति धात्री मनोदयत्। स शाशयानमुपव्रज्य दृष्ट्वानुत्तारलोचनं प्राणेन्द्रियात्मभिस्त्यक्तं हतास्मीत्यपतद्भुवि। तस्यास्तदाकर्ण्यभृशा तुरं स्वरं ग्रन्थ्याकराभ्यामुरोच्चकैरपि प्रवेश्य राज्ञी त्वरयात्मजान्तिकं ददर्श बालं सहसामृतं सुतं। पपात भूमौ परिवृद्धया शुचा मुमोह विभ्रष्टशिरोरुहाम्बरा। ततो नृपान्तः पुरवर्तिनो जना नराश्च नार्यश्च निशम्य रोदनम्। आगत्य तुल्यव्यसनाशु दुःखितास्तास्य व्यलीकं रुरुदुःकृतागशः। श्रुत्वामृतं पुत्रमलक्षितान्तकं विनष्टदृष्टि प्रतपंस्खलन् पथि। स्नेहानुबन्धैर्हितया शुचाभृशं विमूर्छितो प्रकृतिर्द्विजैर्वृतः। पपातबालस्य सपादमूले मृतस्य विस्रस्यरोरुहाम्बरः। दीर्घं श्वसन् बाष्पकलोपरोधतो निरुद्धकण्ठो न शशाक भाषितुं। पतिं निरीक्षोरुशुचार्पितं तदा मृतं च बालं सुतमेकसन्तितं। जनस्य राज्ञी प्रकृतेश्च हदरुजं सती दधाना विललापचित्रधा। स्तनद्वयं कुङ्कुमगन्धमण्डितं निषिञ्चति साञ्जनबाष्पबिन्दुभिः। विकीर्य केशान् विगलत्सृजश्रुतं शुशोच चित्रं कुररीव सुस्वरम्। अहो विधातस्त्वमतीव बालिशो
यस्त्वात्मषष्ट्य प्रतिरूपमीहसे परेऽनुजीवत्यपरस्य यामतिर्विपर्ययश्चेत्त्वमसि ध्रुवपर न हि क्रमश्चेदिह मृत्युजन्मनो शरीरिणामस्तु तदात्मकर्मभिः यस्नेहपाशो निजसर्गवृद्धये स्वयं कृतस्ते तमिमं विवृश्यसि त्वं तात नार्हसि च मा कृपणामनाथां त्यक्तुं विचक्षपितरं तव शोकतप्तम् अञ्जस्तरेम भवता प्रजदुस्तरं यद्ध्वान्तं न याय करुणेन यमेन दूरम् उत्तिष्ठतात इत्तैमे शिशवो वयस्या त्वामाह्वयन्ति नपनन्दनसंविहर्तुं सुप्तश्चिरं यशनया च भवान् परीतो भुङ्क्षस्तनं पिबशुचो हरनः स्वकानां नाहं तनूजदृशे हतमङ्गलाते मुग्धस्मितं मुदितवीक्षणमाननाब्जं किं वा गतोऽस्य पुररन्वयमन्यलोकं नीतो ग्रणेन न शृणोमि कलागिरस्ते। श्रीशुक उवाच विलम्पन्त्यामृतं पुत्रम् इति चित्रविलापनैः चित्रकेतुभृशं तप्तो मुक्तकण्ठो रुरोदः तयोर्विलपितो सर्वे दम्पत्योस्तदनुव्रताः रुरोदो स्म नरा नार्यः सर्वमाशीदचेतनम् एवं कश्मलमापन्नं नष्टसंयमनायकं ज्ञात्वाङ्गिरा नाम मुनिराजगाम स नारदः। जय जय स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे चित्रकेतुर्विलापो नाम चतुर्दशोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो नमः।